అందరికీ నమస్కారం నారద మహర్షి రచించిన మహామహిమాన్వితమైన శ్రీ దత్తాత్రేయ స్తోత్రం జటాధరం పాండురంగం శూలహస్ కృపానిధిం సర్వరోగహరం దేవ దత్తాత్రేయ మహంభజే జగదుపత్తికర్త స్థితి సంహారహేత भवपाशविमुक्ताय दत्तात्रेय नमोस्तु ते जराजन्मविनाशाय देहशुद्धिकराय च दिगम्बरदयामूर्ते दत्तात्रेय नमोस्तु ते कर्पूरकान्तिदेहाय ब्रह्ममूर्तिधराय च वेदशास्त्रपरिज्ञाय दत्तात्रेय नमोस्तु ते ह्रस्वदीर्घकृशस्थूला नामगोत्रविवर्जिता पञ्चभूतैकदीप्ताय दत्तात्रेय नमोस्तु ते यज्ञभोक्ते च यज्ञाय यज्ञरूपधराय च यज्ञप्रियाय सिद्धाय दत्तात्रेय नमोस्तु ते आदौ ब्रह्मा हरिर्मध्ये ह्यन्ते देवः सदाशिवः मूर्तित्रयस्वरूपाय दत्तात्रेय नमोस्तुते भोगालयाय भोगाय योगयोग्याय धारिणे जितेन्द्रियजितज्ञाय दत्तात्रेय नमोस्तु ते दिगम्बराय दिव्याय दिव्यरूपधराय च सदोदितपरब्रह्मा दत्तात्रेय नमोस्तु ते जम्बूद्वीपे महाक्षेत्रे मातापुरनिवासिने जयमानसतां देवा दत्तात्रेयनमोस्तु ते भिक्षाटनं गृहे ग्रामे पात्रं करे नानास्वादमयी भिक्षा दत्तात्रेय नमोस्तु ते ब्रह्मज्ञानमयी मुद्रा वस्त्रे चाकाशभूतले प्रज्ञानघनबोधाय दत्तात्रेय नमोस्तु ते अवधूतसदानन्दा परब्रह्मस्वरूपिणे विदेहदेहरूपाय दत्तात्रेय नमोस्तु ते सत्यरूप सदाचारा सत्यधर्मपरायणा सत्याश्रयपरोक्षाय दत्तात्रेय नमोस्तु ते शूलहस्तगदापाणे वनमाला सुकन्धरा यज्ञसूत्रधर ब्रह्मन् दत्तात्रेय नमोस्तु ते क्षराक्षरस्वरूपाय परात्परतराय च दत्तमुक्तिपरस्तोत्रा दत्तात्रेय नमोस्तु ते दत्तविद्याढ्यलक्ष्मी सा दत्तस्यात्मस्वरूपिणे गुणनिर्गुणरूपाय दत्तात्रेय नमोस्तु ते शत्रुनाशकरं स्तोत्रं ज्ञानविज्ञानदायकं सर्वपापं शमं याति दत्तात्रेय नमोस्तु ते इदं स्तोत्रं महद्दिव्यं दत्तप्रत्यक्षकारकं दत्तात्रेयप्रसादाच्च नारदेन प्रकीर्तितम् శ్రీ నారద నారద విరచితం దత్తాత్రేయ స్తోత్రం